मी वैद्य सुश्रुत लिंगाडगेळ. अष्टांग हृदय संहितेतील सूत्रस्थानातील 6वा अध्याय अन्नस्वरूप विज्ञानीय आता आपण ऐकूयात. अष्टांग हृदये सूत्रस्थानम षष्ठोऽध्यायः अथातोऽन्नस्वरूप विज्ञानीयमध्यायं व्याख्यास्यामः इति हस्माहुरात्रयादयो महर्षयः. अथ शूकधान्यवर्गः. रक्तो महान् सकलमस्तूर्णकशकुनारुतः सारामुखो दीर्घशूको रोध्रशूकः सुगन्धिकः पुण्ड्रः पाण्डुः पुण्डरीकः प्रमोदो गौरसारिवौ काञ्चनो महिषः शूको दूषकः कुसुमाण्डकः लाङ्गलालो हवालाख्यः कर्दमः शीतभीरुकाः पतङ्गास्तपनीयाश्च ये चान्ये शालयः शुभाः स्वादुपाकरसः स्निग्धा वृष्याबद्धाल्पवर्चसः कषायानुरसः पथ्या लववो मूत्रराहिमाः शूकचेषु वरस्तत्र रक्तस्तृष्णात्रदोषः महांस्तमनुकलमस्तैचाप्यनुततः परे यवकाः यनः पांसुबाष्पनैषधकादयः स्वादूष्णागुरवस्निग्धः पाकेम्लः श्लेष्मपित्तलाः सृष्टमूत्रपुरीषाश्च पूर्वं पूर्वै च निन्दिताः स्निग्धो ग्राही लघुस्वादुस्त्रदोषग्नस्थिरो हिमः षष्टिको व्रीहिषु श्रेष्ठो गौरश्चासितगौरतः ततः क्रमान् महाव्रीहि कृष्णव्रीहि चतुमुखाः कुक्कुटाण्डकलावाख्य पारावतकशूकराः वरकोद्दालकोज्ज्वाल चीनशारददर्दुराः गन्धनः कुर्विन्दाश्च गुणैरल्पान्तरः स्मृताः स्वादुरम्लविपाकोऽन्यो व्रीहिः पित्तकरो गुरुः बहुमूत्रपुरीषोष्मात्रदोषस्त्वेव पाटलः कङ्गुको द्रवनीवार श्यामाकादिहिमं लघु तृणधान्यं पवनकृल्लेखनं कफपित्तरुत् भग्नसन्धानकृत्तत्र प्रयङ्गुर्ब्रूहणी गुरुः कोरदूषः परङ्ग्राही स्पर्शे शीतो विशापः रूक्षशीतो गुरुस्वादुःसरो विड्वातकृद्यवः वृष्यस्थैर्यकरो मूत्रमेतः पित्तकफाञ्जयेत् पीनसश्वासकासोरुस्तम्भकण्ठत्वगामयान् न्यूनो यवादनुयवः रूक्षोष्णो वंशजो यवः वृष्यः शीतो गुरुस्निग्धो जीवनो वातपित्तः सन्धानकारी मधुरो गोधूमस्थैर्यकृत्सरः पथ्यानन्दी मुखी शीता कषाय मधुरा लघुः इति शूकधान्यवर्गः. अथ शिम्बीधान्यवर्गः. मुद्गाढकी मसूरादिशिम्बीधान्यं विबन्धकृत् कषायं स्वादुसङ्ग्राहि कटुपाकं हिमं लघु मेतश्लेष्मास्रपित्तेषु हितं लेपोपसेकयोः वरोत्रमुद्गोल्पचलः कलायस्त्वतिवातलः राजमाशो नीलकरो रूक्षो बहुशकृत् गुरुः
उष्णः कुलस्थः पाकेम्दः शुक्राश्मश्वासपीनसान् कासार्षः कफवातांश्च घ्नन्ति पित्तास्रदः परम् निष्पावो वातपित्तास्रस्तन्यमूत्रकरो गुरुः सरोविदा हि दृक्शुक्र कफशो भविषापहः माशस्निग्धो बनश्नेष्म मलपित्तकरस्सरः गुरूष्णो निलहास्वादुः शुक्रवृद्धिविरेककृत् फलानि माशवद्विद्यात् काकाण्डोलात्मगुप्तयोः उष्णस्त्वच्चो हिमस्पर्शे केश्यो बल्यस्तिलो गुरुः अल्पमूत्रः कटुः पाके मेधाग्निकपपित्तकृत् स्निग्धो मास्वादुतिक्तोष्णा कफपित्तकरी गुरुः दृक्शुक्ररुत्कटुः पाके तद्वद्बीजं कुसुम्भजम् माशोऽत्र सर्वेष्ववरो यवकः शूकचेषु च नवन्धान्यमविष्यन्ति लघुसंवत्सरोषितम् शीघ्रजन्म तथा सूप्यन्निस्तुषं युक्तिवर्जितम् इति शिम्बीधान्यवर्गः। अथ कृतान्नवर्गः। मण्डपेया विलेपीनामोदनस्य च लाघवम् यथा पूर्वं शिवस्तत्र मण्डो वातानुलोमनः त्रुड्ग्लानिदोषशेषघ्नः पाचनो धातु साम्यकृत् स्रोतो मार्दवकृत्स्वेदी सन्दुक्षयति चानलम् क्षत्रोष्णाग्लानिदौर्बल्य कुक्षिरोगज्वरापः मलानुलोमनी पथ्यापेयादीपनपाचनी विलेपी ग्राहिणी हृद्या तृष्णाग्निदीपनीहिता व्रणाक्षिरोगसंशुद्ध दुर्बलस्नेहपायिनाम् सुधौतः प्रसृतस्मिन्नोत्यक्तोष्मा चौदनो लघुः यश्चाग्नेयौषधक्वाथ सादितो बृष्टतण्डुलः विपरीतो गृहक्षीरमांसाद्यर्यश्च सादितः इति द्रव्यक्रियायोगमानाद्यः सर्वमादिशेत् ब्रूहणः प्रीणनो वृष्यश्चक्षुष्यो व्रणहारसः मौद्गस्तु पथ्यः संशुद्धव्रणकण्ठाक्षिरोगिणाम् वातानुलोमी कौलत्तो गुल्मतूनी प्रतूनिजित् तिलपिण्याकविकृतिः शुष्कशाकं विरूढकम् शाण्डाकीवटकन्दृग्लन् दोषलङ्लपनं गुरु रसाला ब्रूहणी वृष्या स्निग्धा बल्या रुचिप्रदा श्रमक्षुत्रुट्कलमहरं पानकं प्रीणनं गुरु विष्टम्भिमूत्रनमृत्यं यथा द्रव्यगुणै च तत् लाजास्त्रोच्छर्यति सारमेहमेदः कफच्छिदः कासपित्तोपशमनादीपनालभवो हिमाः पृथुका गुरवो बल्याः कफविष्टम्भकारिणः धानाविष्टम्भिनी रूक्षा तर्पणी लेखनी गुरुः सक्तवो लघवः क्षत्रश्रमनेत्रामयव्रणान्
घ्नन्ति सन्तर्पणः पानात् सद्य एव बलप्रदाः नोदकान्तरितान्नद्भिर्न निशायान्न केवलान् न भुक्त्वा न द्विजश्चित्वा सप्तू नद्यान्न वा बहून् पिण्याकोगलपनोरूक्षो विष्टम्भी दृष्टिदूषणः वेसवारो गुरुस्निग्धो बलोपचयवर्धनः मुद्गादिजास्तु गुरवो यथा द्रव्यगुणानुगाः कुकूलकर्परभ्राष्ट्र कन्वङ्गार विपाचितान् एकयोनीन् लघून् विद्यादपूपानुत्तरोत्तरम् इति कृतान्नवर्गः अथमांसवर्गः हरिणेन कुरङ्गर्क्षो गोकर्णमृगमातृकाः शशशम्बरचारुष्क शरभात्या मृगाः स्मृताः लाभवार्तीकवर्तीररक्तवर्त्मककक्कुभाः कपिञ्जलोपचक्राख्य चकोरकुरुवाहवः वर्तको वर्तिका चैव तित्तिरिः क्रकरः शिखी ताम्रचूडाख्यबकर गोनर्दगिरिवर्तिकाः तथा शारबदेन्द्राभवरटाद्याश्च विष्किराः जीवै जीवकदात्यूह भृङ्गाभ्वशुकसारिकाः लट्वाकोकिनहारीत कपोतचटकादयः प्रतुदः भेकगोधा हिष्वाविदाद्या बिलेशयाः गोखराश्वतरोष्ट्राश्व द्वीपिसिंहर्क्षवानराः मार्जारमूषकव्याघ्र वृकभृतरक्षवः लोपाकजम्बुकश्येन चाशवान्तादवायसाः शशग्नीभासकुररगृध्रोलूककुलिङ्गकाः धूमिकामधुहाचेति प्रसहा मृगपक्षिणः वराहमैषण्यं कुरुरोहितवारणाः सृमरश्च मरः खड्गो गवयश्च महामृगाः हंससारसकादम्ब बककारण्डवप्लवाः बलाकोत्क्रोशचक्राफ मत्कुक्रौञ्चादयोपचराः मत्स्यारोहितपाठीन कूर्मकुम्भीरकर्कटाः शुक्तिशङ्खोत्रशम्बूकशफरीवर्मिचन्द्रिकाः चुलूकीनक्रमकर शिशुमारतिमिङ्गिलाः राजीचिनिचिमाद्याश्च मांसमित्याहुरष्टधा मृग्यं वैष्किरिकङ्की च प्रातुदै च बिलेशयम् प्रासहै च महामृग्यमप्चरं मात्स्यमष्टधा यो निष्वजावी व्यामिश्र गोचरत्वादनिश्चिते आद्यान्त्याजाङ्गलानूपा मध्यौ साधारणौ स्मृतौ तत्र बद्धमलाः शीतालकवोजाङ्गलाहिताः पित्तोत्तरे वातमध्ये सन्निपाते कफानुगे दीपनः कटुकः पाके ग्राही रूक्षो हिमः शशः
ईषदुष्णगुरुस्निग्धा ब्रूहणावर्तकादयः तित्तिरिस्तेष्वपि वरो मेधाग्निबलशुक्रकृत् ग्राही वर्ण्यो निलोद्रिक्तसन्निपातहरः परम् नातिपथ्यः शिखीपथ्यः श्रोत्रस्वरवयो दृशाम् तद्वच्च कुक्कुटो वृष्यः ग्राम्यस्तुष्णेष्मलो गुरुः मेधानलकरारुद्यः क्रकरः सोपचक्रकाः गुरुः सलवणः काणकपोतः सर्वदोषकृत् चटकः श्लेष्मलः स्निग्धा वातग्नः शुक्रलः परम् गुरूष्णस्निग्धमधुरा वर्गाश्चातो यथोत्तरम् मूत्रशुक्रकृतो बल्या वातघ्नः कफपित्तलाः शीता महामृगास्ते शुक्रप्यादप्रसहः पुनः लवणानुरसः पाके कटुका मांसवर्धनाः जीर्णार्शो ग्रहणी दोष शोषार्तानां परं हिताः नातिशीतगुरुस्निग्धं मांसमाजमदोषलम् शरीरधातु सामान्यादनभिष्यन्ति ब्रूहणम् विपरीतमतो ज्ञेयमाविकं ब्रूहणन्तु तत् शुष्ककासश्रमात्यग्निविषमज्वरपीनसान् कार्शं केवलवातांश्च गोमांसं सन्नियच्छति उष्णो गरीयान् महिषस्वप्नदार्ढ्यबृहत्वकृत् तद्वद्वराहः श्रमः शुचिशुक्रफलप्रदः मत्स्यः परं कफकरः चिनिचीमस्त्रदोषकृत् लावरोहितगोधैणः स्वे स्वे वर्गे वरः परम् मांसं सद्यो हतं शुद्धं वयस्थै च पचेत् त्यजेत् मृतं कृशं भृशं मेद्यं व्याधिवारिविषैर्हतम् पुंस्त्र्योः पूर्वपश्चार्धे गुरुणी गर्भिणी गुरुः लघुर्योषित् चतुष्पात्सु विहङ्गेषु पुनः पुमान् शिरस्कन्धोरुपृष्ठस्य कट्यः सप्तोश्च गौरवम् तथामपक्वाशययोर्यथा पूर्वं विनिर्दिशेत् शोणितप्रभृतीनां च धातूनामुत्तरोत्तरम् मांसाद्गरीयो वृषणमेढ्रवृक्कयकृत्कुदम् इति मांसवर्गः अथ शाकवर्गः शाकं पाठाषठी सूषा सुनिषण्णसतीनजम् त्रिदोषघ्नं लघुग्राहिसराचक्षववास्तुकम् सुनिषण्णोऽग्निकृद्वृष्यस्तेषु राचक्षवः परम् ग्रहण्यर्षो विकारघ्नः वर्चो भेदितु वास्तुकम् हन्ति दोषत्रयङ्कुष्ठं वृष्या सोष्णारसायनी काकमाची सरास्वर्या चाङ्गेर्यम्लाग्निदीपनी ग्रहण्यर्षो निरश्लेष्म हितोष्णाग्राहिणी लघुः पटोलसप्तनारिष्ट शार्ङ्गेष्टावलभुजामृताः वेत्राग्रबृहती वासा कुतिलीतिलपर्णिकाः मण्डूकपर्णी कर्कोटकारवेल्लकपर्पटाः
नाडीकलायवो जिह्वा वार्ताकं वनतिक्तकम् करीरङ्कुलकन्नन्दी कुचैलाशकुलादनी कटिल्लं केम्बुकं शीतं सकोशातककर्कशम् तिक्तं पाक्यकटुग्राहि वातलं कफपित्तचित् हृद्यं पटोलं कृमिनुत्स्वादुपाकं रुचिप्रदम् पित्तलन्दीपनं भेदि वातघ्नं बृहती द्वयम् वृषन्त्वमिकासग्नं रक्तपित्तहरं परम् कारविल्लं सकटुकन्दीपनं कफचित्परम् वार्ताकं कटुतिक्तोष्णं मधुरं कफवातजित् सक्षारमग्निजननं मृत्यं मृच्यमपित्तलम् करीरमाध्मानकरं कषायं स्वादुतिक्तकम् कोशातकावल्कुचकौ भेदिनावग्निदीपनौ तण्डुलीयो हिमोरूक्षस्वादुपाकरसो लघुः मतपित्तविषास्रग्नः मुञ्जातं वातपित्तजत् स्निग्धं शीतं गुरुस्वादुप्रोहणं शुक्रकृत्परम् गुरुवीसरातुपालङ्क्या मदग्नी चाप्युपोदका पालङ्क्यावत् स्मृतैचैचुः स तु सङ्ग्रहणात्मकः विदारी वातपित्तघ्नी मूत्रनास्वादुशीतला जीवनी बृंहणी कण्ठ्या गुरुवी वृष्या रसायनम् चक्षुष्या सर्वदोषघ्नी जीवन्ती मधुरा हिमा कूष्माण्डतुम्बकालिङ्ग कर्कारवैर्वारुतिण्डिशम् तथा त्रपुसचीनाक चिर्भटं कफवातकृत् भेदिविष्टं व्यविष्यन्ति स्वादुपाकरसं गुरु वल्लीफलानां प्रवरं कूष्माण्डं वातपित्तचित् वस्तिशुद्धिकरं वृष्यं त्रपुसन्त्वतिमूत्रलम् तुम्बं रूक्षतरङ्ग्राहि कालिङ्गैर्वारुचिर्भटम् बालं पित्तहरं शीतं विद्यात् पक्वमतोऽन्यथा शीर्णवृन्तं तु सक्षारं पित्तलं कफवातजित् रोचनन्दीपनं मृत्यमष्टीलानाहनुल्लघु मृणालबिसशालूककुमुदोत्पलकन्दकम् नन्दीमाशककेलूट शृङ्गाटककसेरुकम् क्रौञ्चादनं कलोड्यै च रूक्षं ग्राहि हिमं गुरु कलम्बनालिकामार्शकुटीजरकुतुम्बकम् चिल्लीलट्वाकलोणीकाकुरूटकगवेधुकम् जीवन्तझुञ्ज्वेडगज यवशाकसुवर्चलाः आलुकानि च सर्वाणि तथा सूप्यानि लक्ष्मणम् स्वादुरूक्षं सलवणं वातश्लेष्मकरं गुरु शीतलं सृष्टविण्मूत्रं प्रायो विष्टभ्यजीर्यति स्विन्नन्निष्पीडितरसं स्नेहाढ्यन्नातिदोषलम्
लघुपत्रा त्वया चिल्ली सा वास्तुकसमामता तर्कारी वर्णं स्वातु सतिक्तं कफवातजत् वर्ष्याब्वौ कालशाकै च सक्षारं कटुतिक्तकम् दीपनं भेदनं हन्ति गरशोभकफानिलान् दीपनः कपवातग्नश्चिरिबिल्वाङ्कुरः सराः शतावर्यङ्कुरास्तिक्ता वृष्या दोषत्रयापहाः रूक्षो वंशकरीरस्तु विदाही वातपित्तलः पत्तूरो दीपनस्तिक्तः प्लीहार्षः कफवातजत् कृमिकासकफोत्क्लेदान् कासमर्दो जयेत्सरः रूक्षोष्णमम्लं कौसुम्भं गुरुपित्तकरं सरम् गुरूष्णं सार्षपं बद्धविण्मूत्रं सर्वदोषकृत् यद्बालमव्यक्तरसं केचित् क्षारं सतिक्तकम् तन्मूलकन्दोषहरं लघुसोष्णं नियच्छति गुल्मकासक्षयश्वासव्रणनेत्रगलामयान् स्वराग्निसादोदावर्त पीनसांश्च महत्पुनः रसे पाके च कटुकम् उष्णवीर्यन्त्रदोषकृत् गुर्वविष्यन्ति च स्निग्धसिद्धं तदपि वातजत् वातश्लेष्महरं शुष्कं सर्वमामन्तु दोषलम् कटूष्णो वातकफः पिण्डालुः पित्तवर्धनः कुठेरशि गुरुसुरस सुमुखासुरिभूस्तृणम् फणिज्यार्जकजम्बीर प्रभृतिग्राहिशालनम् विदाहि कटुरूक्षोष्णं मृद्यन्दीपनरोचनम् दृक्शुक्रकृमिरुत्तीक्ष्णं दोषोत्क्लेशकरं लघु हिद्माकाशविषश्वास पार्श्वरूपूतिगन्धः सुरसस्सु मुखो नातिविदाही गरशोभः आर्द्रिकातिक्तमधुरा मूत्रलान च पित्तकृत् लशुनो वृषतीक्ष्णोष्णः कटुपाकरसस्सरः हृद्यः केश्यो गुरुर्वृष्यः स्निग्धो रोचनदीपनः भग्नसन्धानकृत्पल्यो रक्तपित्तप्रदूषणः किलासकुष्ठगुल्मार्शो मेहकृमिकफानिलान् सहितमापीनसश्वास कासान् हन्ति रसायनम् पलाण्डुस्तद्गुणन्यूनः श्लेष्मलो नातिपित्तलः कफवाथार्षसाम्पथ्यः स्वेदेभ्यवरुतौ तथा तीक्ष्णो ग्रैजनको ग्राही पित्तिनां हितकृन्नसः दीपनः सूर्णोरुच्चः कफग्नो विशदो लघुः विशेषातर्षसाम्पथ्यः भूकन्दस्त्वतिदोषलः पत्रे पुष्पे फले नाले कन्दे च गुरुताक्रमात् वराशाकेषु जीवन्ति सार्षपन्त्ववरं परम् इति शाकवर्गः अत फलवर्गः द्राक्षाफलोत्तमावृष्या चक्षुष्या सृष्टमूत्रविट् स्वादुपाकरसा स्निग्धा सकर्षा याहि मा गुरुः
निहन्त्यनिलपित्तास्रतिक्तास्यत्वमदात्ययान् तृष्णाकाशश्रमश्वासः स्वरभेदक्षतक्षयान् उद्रिक्तपित्ताय जयति त्रीन् दोषान् स्वादुदारिमम् पित्ताविरोधिनात्युष्णमम्लं वातकफापहम् सर्वं हृद्यं लघुस्निग्धं ग्राहिरोचनदीपनम् मोचखर्जूरपनस नारिकेलपरूषकम् आम्राततालकाश्मर्य राजादनमधूकजम् सौवीरभद्राङ्कुल्ल फल्गुश्लेष्मातकोद्भवम् वातामाभिषुकाक्षोडमुकूलकनिकोचकम् उरुमाणं प्रियालय च ब्रूहणं गुरुशीतलम् दाहक्षतक्षयहरं रक्तपित्तप्रसादनम् स्वादुपाकरसं स्निग्धं विष्टम्बिकपशुक्रकृत् फलन्तु पित्तलन्तालं सरङ्काश्मर्यचं हिमम् शकृन्मूत्रविबन्धघ्नं केश्यं मेद्यं रसायनम् वातामाद्युष्णवीर्यन्तु कफपित्तकरं सरम् परं वातहरं स्निग्धमनुष्णन्तु प्रियालजम् प्रियालमज्जामधुरो वृष्यः पित्तानिलापहः कोलमज्जागुणस्तत्वत्पृच्छर्दिः कासचिच्चसः पक्वं सुदुर्जरं बिल्वन् दोषलं पूतिमारुतम् दीपनं कफवातघ्नं बालं ग्राह्युभयै च तत् कपित्थमामं कण्ठघ्नं दोषनं दोषघातितु पक्वं हिध्मावमथुचित् सर्वं ग्राहि विषापहम् जाम्बवङ्गुर्विष्टं विशीतलं वृषवातलम् संग्राहि मूत्रशकृतोरकण्ठ्यं कफपित्तचित् वातपित्तास्रकृद्बालं बद्धास्ति कफपित्तकृत् गुरुवाम्रं वातचित् पक्वं स्वाद्वं लं कफशुक्रकृत् वृक्षाम्लं ग्राहि रूक्षोष्णं वातश्लेष्महरं लघु शम्यागुरूष्णं केशग्नं रूक्षं पीलुतु पित्तलम् कफवातहरं भेदिप्लीहार्षः कृमिगुल्मनुत् सतिक्तं स्वादु यत्पीनुनात्युष्णं तत्र दोषचित् त्वक्तिक्तकटुका स्निग्धा मातुलुङ्गस्य वातचित् ब्रूहणं मधुरं मांसं वातपित्तहरं गुरु लघुतत्केसरङ्कासश्वासहिध्मामदात्ययान् आस्य शोषानिनश्लेष्म विबन्धच्छर्द्यरोचकान् गुल्मोदरार्षः शूलानि मन्दाग्नित्वयि च नाशयेत् भल्लातकस्य त्वं मांसं ब्रूहणं स्वादुशीतलम् तदस्थ्यग्निसमं मेध्यं कफवातहरं परम् स्वाद्वं लं शीतमुष्णै च द्विधा पाले मतं गुरु रुच्चमत्यग्निशमनं रुच्चं मधुरमारुकम् पक्वमाशु जरां याति नात्युष्णगुरुदोषलम् द्राक्षापरूषकैचार्द्रमम्लं पित्तकफप्रदम् गुरूष्णवीर्यं वातघ्नं सरं सकरमर्दकम् तथाम्लङ्कोलकर्कन्धुलकुचाम्रातकारुकम् ऐरावतन्तशठं सतूदं मृगलिण्डिकम्
नातिपित्तकरं पक्वं शुष्कै च करमर्दकम् दीपनं भेदनं शुष्कमम्लीकाकोलयोः फलम् तृष्णाश्रमक्लमच्छेदिलग्विष्टं कफवातयोः फलानामवरं तत्र लकुचं सर्वदोषकृत् हिमानलोष्णदुर्वातव्याललालादिदूषितम् जन्तुजुष्टै जले मग्नमभूमिजमनार्तवम् अन्यधान्ययुतं हीनवीर्यै जीर्णतयाति च धान्यं त्यजेत् तथा शाकं रूक्षसिद्धमकोमलम् असंजातरसन्तद्वत् शुष्कै चान्यत्र मूलकात् प्रायेण फलमप्येवं तथामं बिल्ववर्जितम् इति फलवर्गः। अथौषधवर्गः विष्यन्दिलवणं सर्वं सूक्ष्मं सृष्टमलं मृदु वातघ्नं पाकितीक्ष्णोष्णं रोचनं कफपित्तकृत् सैन्धवं तत्र सस्पादुवृष्यं हृद्यन्त्रदोषनत् लघ्वनुष्णं दृशः पथ्यमविदाय्यग्निदीपनम् लघुसंवर्चनं हृद्यं सुगन्ध्युद्गारशोधनम् कटुपाकं विबन्धघ्नं दीपनीयं रुचिप्रदम् ऊर्ध्वातः कफवातानुलोमनं बिडम् विबन्धानाहविष्टम्भ शूलगौरवनाशनम् विपाके स्वादु सामुद्रं गुरुश्लेष्म विवर्धनम् सतिक्तकटुकक्षारन्तीक्ष्णमुत्क्लेदि च उद्भिदम् कृष्णे सौवर्चनगुणा लवणे गन्धवर्जिताः रोमकं लघुपांसूत्थं सक्षारं श्लेष्मलं गुरु लवणानां प्रयोगे तु सैन्धवादिप्रयोजयेत् गुल्मरुद्ग्रहणी पाण्डुप्लीहानाहगलामयान् श्वासार्षः कफकासांश्च शमयेत्यवशूकजः क्षारः सर्वश्च परमन्तीक्ष्णोष्णः कृमिजिल्लघुः पित्तासृग्दूषणः पाकी छेद्यरुद्यो विदारणः अपथ्यः कटुलावण्यात् शुक्रौजः केशचक्षुषाम् हिङ्गुवातकफानाः शूलग्नं पित्तकोपनम् कटुपाकरसंमृत्यन्दीपनं पाचनं लघु कषाया मधुरापाके रूक्षा विलवणा लघुः दीपनी पाचनी मेध्या वयसस्थापनी परम् उष्णवीर्यासरायुष्या बुद्धीन्द्रियबलप्रदा कुष्ठवैवर्ण्यवैश्वर्य पुराणविषमज्वरान् शिरोक्षिपाण्डुरुद्रोग कामलाग्रहणी गदान् सशोषशोभातीसारमेदमोहवमिक्रिमीन् श्वासकाशप्रसेकार्षः प्लीहानाहगरोदरम् विबन्धं स्रोतसाङ्गुल्ममूरुस्तम्भमरोचकम् हरीतकी जयेद्व्याधींस्तांस्तांश्च कफवातजान् तद्वदामलकं शीतमम्लं पित्तकफापहम्
कटुपाके हिमङ्केश्यमक्षमीशच्च तद्गुणम् इयं रसायनवरात्रिफलाक्ष्यामयापहा रोपणी त्वग्गतक्लेद मेदो मेह कफास्रजित् सकेसरै चतुर्जातं त्वक्पत्रैलन्त्रिजातकम् पित्तप्रकोपितीक्ष्णोष्णं रूक्षं रोचनदीपनम् रसे पाके च कटुकं कफघ्नं मरिचं लघु श्लेष्मला स्वादुशीतार्द्रा गुरुवी स्निग्धा च पिप्पली सा शुष्का विपरीता तस्निग्धा वृष्या रसे कटुः स्वादुपाका निदश्नेष्म श्वासका सापहासरा नतामत्युपयोजीत रसायन विधिं विना नागरन्दीपनं वृष्यं ग्राह्यरुद्यं विबन्धनुत् रुच्चं लघुस्वादुपाकं स्निग्धोष्णं कफवातजित् तद्वदार्द्रकमेतच्च त्रयन्त्रिकटुकै जयेत् स्थौल्याग्निसदनश्वास कासश्नीपदपीनसान् चविका पिप्पलीमूलं मरिचाल्पान्तरं गुणैः चित्रकोऽग्निसमः पाके शोभार्षः कृमिपुष्ठः पैचकोलकमेतच्च मरिचेन विना स्मृतम् गुल्मप्लीहोदरानाः शूलग्नन्दीपनं परम् बिल्वकाश्मर्यतर्कारी पाटलाटिण्टुकैर्महत् जयेत्कषायतिक्तोष्णं पैचमूलं कफानिलौ ह्रस्वं बृहत्यंशुमती द्वयगोक्षरकस्मृतम् स्वादुपाकरसन्नातिशीतोष्णं सर्वदोषजित् बला पुनर्नवैरण्ड शूर्पपर्णी द्वयेन तु मध्यमं कफवातघ्नं नातिपित्तकरं सरम् अभीरुवीराजीवन्ती जीवकर्षपकस्मृतम् जीवनाख्यं तु चक्षुष्यं वृष्यं पित्तानिलापहम् तृणाख्यं पित्तचिद्गर्भकासेक्षुशरशालिभिः इत्यौषधवर्गः शूकशिम्बीजपक्वान्न मांसशाकफलौषधैः वर्गितैरन्नलेशोऽयमुक्तो नित्योपयोगिकः इति सूत्रस्थाने षष्ठोऽध्यायः।